भगवत गीता बारावा अध्याय ओम श्री परमात्मने नमः अथ द्वादशोध्याय अर्जुन उवाच एवं सततयुक्ताये ये भक्तास्ता पर्युपासते ये चाप्यक्षरम्यक्त योग श्रीभगवानुवाच मय्या वेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतः ते मे युक्ततमामतः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलं ध्रुवं सन्नियं मे ध्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् एव अव्यक्ताहिगतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात्पार्थ मय्यावेशितचेतसां मय्येव मन आधस्त्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेप्यसमर्थोऽसि मत्कर्मो परमो भव मदर्थमपि कर्माणि कुर्वन्सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुर्यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागं त्यागात् शान्ति अनन्तरम् अद्वैष्टा सर्वभूता मैत्र करुण एव निर्ममो निरहंकार समदुःखसुखक्षमी सुख क्षमी योगी यता दृढ़ निश्चय मय्यर्पित मनोबुद्धि प्रिया यस्मा लोको लोकानो दुजते जयः हर्षाम हर्षभयोद्वयेगैर मुक्तो यः सचमे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गदव्यतः सर्वारम्भ परित्यगी यो मदभक्तः समे प्रियः यो नृश्यसि न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समः शत्रौ च मित्रे च तथामानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्ति तीमान मे प्रयोग न ये तु धर्म्यां रुतमिदं यथोक्तम् पर्यु पासते श्रद्धा नामत परमा पक्तास्ते तीव्रमेव प्रिया ओम तत्सदिति श्रीमद्भागवत उपनिषदसु ब्रह्म विद्यायां योग शास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम द्वादशो अध्यायः धन्यवाद